त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका। सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता। अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा। त्वयैतद्धार्यते विश्वं त्वयैतत् सृज्यते जगत्। त्वयैतत् पाल्यते देवी त्वमस्यन्ते च सर्वदा। विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने। तथा संहरति रूपान्ते जगतोऽस्य जगन्मये। महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी। प्रकृतिस्त्वं हि सर्वस्य गुणत्रयविभाविनी। कालरात्रिर्महारात्रि मोहरात्रिश्च दारुणा। त्वं श्री त्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा। लज्जा पुष्टिस्तथा तुष्टि त्वं शान्ति क्षान्तिरेव च। खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा। शङ्खिनी चापिनी बाण भुषुण्डी परिगायुधा। सौम्या सौम्यतरा शेष सौम्यभ्यत्वति सुन्दरी। परापराणां परमा त्वमेव परमेश्वरी। यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके। तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे मया। यया त्वया जगत्स्रष्टा जगत्पातात्यो जगत्। सोऽपि निद्रावशं नीत कस्त्वां स्तोतुमिहेश्वरः। विष्णुशरीरग्रहणम् अहमीशान एव च। कारितास्ते यतोऽतस्त्वां कस्तोतुं शक्तिमान् भवेत्। सा त्वमित्थं प्रभावै स्वै उदारैर्देवि संस्तुता। मोहयैतौ दुराधर्षौ असुरौ मधुकैटभौ। प्रबोधं च जगत्स्वामी नियतामच्युतो लघु। बोधस्य क्रियतामस्य हन्तुमेतौ महासुरौ।